ॐ स्वाहा चण्डिकायै ॐ दिव्याहते तत्र महासुरेन्द्रे सिंहासुराबह्नि पुरोगमस्तं कात्यायनी पुष्पवरिष्ठलाभा विकासिभक्ता विकासिता स्वाहा चण्डिकायै ॐ देवी प्रपन्नावतोऽखिलस्य प्रसीद विश्वेश्वरि विश्वं विश्वरे देवी चराचरस्य ॐ ह्रीं स्वाहा चण्डिकायै अस्ति दासे अपांसरूपस्थितया तो एतो दवायते कृष्णमलङ्घ्यगिर्जे ॐ ह्रीं स्वाहा चण्डिकायै ॐ चण्डिकायै एका भवन्तु परमोक्तयः ॐ ह्रीं स्वाहा चण्डिकायै ॐ सर्वस्य तस्य शान्ति प्रयच्छामि चतुर्वर्गं वरं देहि अस्माकं वरदो भव अस्माकं वरदो भव। ओम भूर्भुवस्व शाकंभरी घटोदरी दुर्गेश्वरी काली भगवती रामचंडी कुठारी बासली चामुंडा हाराबाई ब्राह्मणी रुद्राणी सावित्री उग्रकंडी शारदा डाकिनी सपाई चाकखाई हुपाई पिंगळा सारका मारका बाजरी हिंगुळा काळजाई काळस्त्री कालिका बालिका सिंहेश्वरी काळंगी पाटोळी चंडिका विजया कल्पाई छाया माया कल्पास्मी कंटाखाई बकलंती पिशाची शोषणी जागोळा मोहिनी सर्पंगी कंटाखाई संचाई तारा हिंगुळा गुंजा हिंगुळाई स्वरूपाई जागुळाई जया प्रमळा कात्यायनी कामतंडी ताणी मंगळा स्वाहा। ओम नमो भगवते वासुदेवाय स्वाहा गणदेवाय ओम ह्रीं भुवनेश्वरी स्वाहा ओम क्लीं कृष्णाय गोविंदाय गोविंदवल्लभाय स्वाहा जगन्नाथाय राधान्य गोवर्धन धारकाय इंद्रदर्पनाशकाय श्रीकृष्णाय ते नमः सर्वजीव सुखाय स्वाहा। ओम कुंडलमंडित गण्डविराजितमनुपमरूपमपूर्वं निर्जितकपले चम्पकमृदुले सरसिजं हरिणगरवं करिकरदासो रसने विषण मुद्गरमरिवरखरवं धरसि हरसि तनुवासि जगत् वितरसि गुरवय सर्वं भगवति वितरसि गुरवय सर्वं भगवति वितरसि गुरवय सर्वं। ओम ह्रीं बगलामुखी सर्वदुष्टानां वाचं खं ब्रह्मं दिवा किल किल बुद्धिनाश ह्रीं ओम बगलामुखी दिव्यं वाणी सिद्धिविधायिनी धायिनी।